Hare Krishna. Let's start our prayers. Om Ajnanatimirantasya Jnananjanashalakaya Chakshurunmilitam Yena Tasmai Shri Gurave Namaha. Namo Om Vishnupadaya Krishna Prashtaya Bhutale Srimate Bhaktivedanta Swaminiti Namine. Namaste Saraswate Deve Gauravani Pracharine Nirvishesha Shunyavade Paschatya Deshatarine. Jai Sri Krishna Chaitanya Prabhu Nityananda Shri Advaita Gadadara Shiva Shadi Gaura Bhakta Vrinda. Hare Krishna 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 Hare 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 Rama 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 Hare Hare. Om Shuklam Bharadaram Vishnum Shashivarnam Chaturbhujam Prasannavadanam Dhyaye Sarvavighnopashantaye Vyasam Vasishtanaptaram Shaktipautram Parasharatmajam Vande Shukatatam Taponidhim Vyasaya Vishnurupaya Vyasarupaya Vishnave Namo Vai Brahmanidaye Vashishtaya Namo Namaha Avikaraya Shuddhaya Nityaya Paramatmane Sadaika Rupaya Vishnave Sarvajishnave Yasya Smaranamatreena Janma Samsara Bandhanat Vimuchyate Namastasmai Vishnave Prabha Vishnave. Om Namo Vishnave Prabha Vishnave. Shri Vaishampayana Uvacha Shruddva Dharmana Sheshena Pavanani cha sarvashah Yudhishthirashantanavam Punarevabhyabhashata. Shri Yudhishthira Uvacha Kimekam Daivatam Loke Kim Vapyekam Parayanam Stuvantakam Tvamarchanta Prapnuyu Manava Shubham. Ko dharma sarvadharmanam bhavatah paramo matah kim japanmuchyate jantu janma samsara bandhanat. Shri Bhishma Uvacha Jagat Prabhum Devadevam Anantam Purushottamam Stuvannama Sahasrena Purushat Satatotitah Tameva Charchayan Nityam Bhaktya Purusham Avyayam Dhyayan Stuvannama Shamshas Yajamana Tameva Cha Anadidanam Vishnum Sarvalokamaheshwaram Lokadaksham Stuvan Nityam Sarvadukkhadigo bhavet Brahmanyam sarvadharmagnam Lokanam kirtivardhanam Lokanadam mahadbhutam Sarvabhuta bhavodbhavam Yesha me sarvadharmanam Dharmodikatamo mataha Yadbhaktya pundarikaksham Savairarchena rasada Paramam yo maheteja Paramam yo mahatapaha
परमं यो महद्ब्रह्म परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययः यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यन्ति पुनरेव युगाक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप्तता देव भगवान् देवकीसुतः अमृतांशुद्भवो बीजम् शक्तिर्देवकी नन्दनः त्रिसामः हृदयं तस्य शान्त्यर्देवि नियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपं दैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीर्विष्णोर्दिव्यसहस्रनाम स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजम् देवकी नन्दनः षष्ठेति शक्तिः उद्भवः शोभनो देव इति परमो मन्त्रः शङ्खभ्रूनन्दकी चक्रीति कीलकम् श्राङ्गदन्वा गदाधर इति अस्त्रम् रताङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामसामदः सामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुः इति दिग्बन्धनः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णोर्प्रीत्यर्थे विष्णोर्दिव्यसहस्रनाम जपे विनियोगः ध्यानम् क्षीरोदन्वत्प्रदेश शुचिमणिविलसत्सैक्यते मौक्तिकानाम् मालाक्लुप्तासनस्तस्फटिकमणिनिभै मौक्तिकैर्मण्डिताङ्ग्रः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्देन पुनीयतरिनलिनकदा शङ्खपाणिमुकुन्दः भूपादौ यस्य नाभिवियदसुरनीलचन्द्रसूर्य च नेत्र कर्णावासा शिरोद्यै मुखमपि दहनो यस्य वास्तेयमाब्धिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यै चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौसेयवासं श्रीवत्साङ्गं कौस्तुभोभाषिताङ्गम् पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम्
नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे शशङ्खचक्रं चकिरीटकुण्डलं च पीतवस्त्रं सरसीरुहेक्षणम् सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमाम्बुदस्याममायताक्षमलङ्कृतम् चन्द्रानानां चतुर्बाहुं श्रीवत्साङ्कितवक्षसम् रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। हरिः ओम्। विश्वं विष्णुर्वषत्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतपावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्तानुभूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता दातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मत्प्रभुः विश्वकर्मा मनुस्वस्ता स्वरिष्ठा स्वरिरो ध्रुवः अग्राय शाश्वतः कृष्णो लोहिताक्ष प्रतर्दनः प्रभूतस्त्रितकुब्धामा पवित्रं मङ्गलं परम् ईशान प्रणद प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधवी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञकृतिरात्मवान् सुरेश शरणं शर्मा विश्वरेतः प्रजाभवा अहः संवत्सरो व्याल प्रत्यया सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वादिरच्युतः वृषाकपीरमेयात्मा सर्वयोगविनुश्रुतः वसुर्वसुमना सत्यः समत्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रो अमृतः शाश्वतस्तानुवरारोहो महातपः सर्वगः सर्वविद्वानु विश्वक्षेनो जनार्दनः वेदो वेदविदाव्यांगो वेदांगो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्टः चतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सहिष्णु जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशु अमोघः सुचिरुचितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशः श्रीमान् अमेयात्मा महाधृत्
माहेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः मरीचिदमनो हंसः सुपर्णो भुजगोत्तमा हिरण्यनाभसुतपा पद्मनाभ प्रजापतिः अमृतो सर्वदृक्सिंहा सन्धाता संस्थितः अजो दुर्मर्शनशास्ता विष्णुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्रग्विवाचस्पतिरुदारदिः अग्रणीर्ब्राह्मणीर् श्रीमान् न्यायो नेतः समीरणः सहस्रमूर्ध विश्वात्मा सहस्राक्षा सहस्रपात् आवर्तनो निवृतात्मा संवृतः संप्रमर्दनः अहः संवत्सरो वाह्नी अनिलोदरणीधरः सुप्रसादा प्रसन्नात्मा विश्वभुग्विभुः सत्कर्ता सत्कृता साधु जानुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टाशिष्टकृचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदा सिद्धिसाधनः वृषाही वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः शुभो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुदो नैकरूपो बृहद्रूपा शिपि विश्वप्रकाशनः ओजस्तेजो द्युतिधरा प्रकाशात्मा प्रतापनः रुद्धस्पष्टक्षरो मन्त्र चन्द्रांशुभास्करद्युतिः अमृतांशुद्भवो भानुशशस्मिदुः औषधं जगतस्येतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाद पावना पावनो नलः कामः कामकृत्कान्ता कामः कामप्रजा प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्राचित् अनन्तजित् विशिष्टदीनं शोषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रतित प्राण प्राणदो वासुवानुजः अपां निधिरधिष्ठानाम् अप्रमत्त प्रतिष्ठितः स्कन्द स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानु आदिदेवः पुरन्दरः अशोकस्तारणस्तारा शूरः शौरिर्जनेश्वरः अनुकूलशतावर्त पद्मी पद्मनिवेक्षणः पद्मनाभो अरविन्दाक्ष पद्मगर्भः शरीरभृत् महार्धिर्वृद्धात्मा महाक्षो गरुडध्वज अतुलशरभो भीमा समायज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः भिक्षरो रोहितो मार्गो हेतुर्दामोदरश्चः महीधरो महाभागो वेदवानमिताशनः उद्भवो शोभनो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थानस्तत्नुतो ध्रुवः परादिर्परमस्पष्टा सुष्टपुष्टशुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः
वैकुण्ठः पुरुषः प्राणः प्राणद प्रणवः पृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टिः परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानु प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्भिन्नः सविष्टो भूधर्मयूपो महामकः नक्षत्रनेमि नक्षत्री शमः शमसमीहनः यज्ञयज्ञो महाद्यशो कृतसत्रं सतां गतिः सर्वदर्शी निवृतात्मा सर्वज्ञो ज्ञानमुत्तमम् मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वापनः स्वावशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भोदनीश्वरः धर्मकृद्धर्मी सदसत्कर्मक्षरम् अविज्ञाता सहस्रांशुर्विदाता कृतलक्षणः गभस्तिनेमि सत्त्वस्ता सिंहो भूता महेश्वरः आदिदेवो महादेवो देवेशो देववृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपः सोमा पुरुजित्पुरुसत्तमः विनयो जय सत्यसन्धो दाशारः सत्त्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरणात्मा महोदधिसयोऽन्तकः अजो महारसस्वभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मत्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदास्त्रिदशद्यक्षा महाशृङ्गकृतान्तककृत् महावराहो गोविन्द सुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितकृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाकण्डपरशु दारुणो द्रविणप्रदः दिवस्पृक्स्वर्वदिव्यासो वाचस्पतिरयो निजः त्रिसामा सामगः सामा निर्वाणं भेषजं विशक् सन्न्यासकृच्चमशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ताक्षेमकृच्चिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमताम्बरः श्रीधर श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्न संशयः उदीर्णः सर्वतः चक्षुरनीशः शाश्वतस्थिरः
भूषयो भूषणो भूतिः अशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमी वीरः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशः केशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देशवपुर्विष्णुर्वीरो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतस्तोत्रणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरणायः मनोजवस्तीर्थकरो वसुदेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोदापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एकोनैकसवक्तः किं यत्तत्पदमुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णहेमाङ्गो वराङ्गश्चन्दनाङ्गदिः वीरः विषमः शून्यो घृताशीरजलश्चलः अमानिमानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रावृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविवेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाचशनिशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववागीश्वरेश्वरः महाहृदो महादत्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुजापनः न्यग्रोदोदुम्बरो स्वस्थः चाणूरान्ध्ररिषूदनः सहस्रार्चिः सप्तजिह्वा सप्तैगा सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृद्भयनाशनः अनुर्बृहत्कृशस्थूलो गुणबृन्निर्गुणो महान् अधृतः स्वाधृतः स्वस्या प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमः क्षमा सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः
सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियारोधः प्रियकृत्प्रीतिवर्धनः विहाय सकलज्योतिषु रविर्विलोचनः सूर्यः सविता रविलोचनः अनन्तभूतभुग्भोक्ता सुखदो नैकदोऽग्रजः अनिर्भिन्नः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिभुः स्वस्ति स्वस्तिभुः स्वस्ति दक्षिणः आरुद्रकुण्डली चक्री विक्रम्यूजितशासनः शब्दाधिकः शब्दसः शिशिरः सर्वरेकरः अक्रूरप्रेषलो दक्षो दक्षिणः क्षमिनाम्बरः विद्वत्तमो वीतभयः पुण्यः श्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः शान्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तः श्रीजितमन्युर्भयापहः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादि भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहासा प्रजागरः ऊर्ध्वगः सप्तदाचारः प्राणदः प्रणवप्पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युचरातिगः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्ञा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृत्यग्नि यज्ञभुग्यज्ञसाधनः यज्ञान्तकृत्यग्निगुह्यम् अन्नमन्नादयेव च आत्मयोनि स्वयं जातो वैकानः सामगायनः देवकी नन्दनः श्रेष्ठः पापनाशनः शङ्खभृद्नन्दकी चक्री शाङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नमः इति वनमाली गदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वनमाली गदीशाङ्गी शङ्की चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नमः इति श्रीभीष्म उवाच इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितम् या इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् न शुभं प्राप्नुयात् किञ्चित् सोमुत्रे च मानव वेदाङ्को ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धस्य शूद्रसुखमावाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मा अर्थार्थी चाप्नुमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम् भक्तिमान् यः सदोत्थाय शुचिस्तगतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं जानाति प्राधान्यमेव च अचलं श्रियमाप्नोति श्रेयः प्राप्नोति अनुत्तमम् न वयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति भवत्यदो बुद्धिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येत
आपन्न आपदः दुर्गान्यतितरोत्यशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यम् भक्तिसमन्वितः वासुदेवाश्रयो मत्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्मा सनातनम् न वासुदेव भक्तानामशुभम् विद्यते क्वचित् जन्म मृत्युजराव्याधि भयम् नैवोपजायते इमं स्तवमदीयाना श्रद्धा भक्तिसमन्वितः युज्येतात्मा सुखशान्ति श्रीधुति स्मृतिकीर्तिभिः न क्रोधो न मात्सर्यम् न लोभो न शुभामतिः भवन्ति कृतपुण्यानाम् भक्तानाम् पुरुषोत्तमे द्यौसचन्द्रार्कनक्षत्राकम् दिशो भूर्महोदधी वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वम् सयोक्षराक्षसम् जगद्वशे वर्ततेजम् कृणास्य चराचरम् इन्द्रियाणि मनोबुद्धिम् सत्त्वम् तेजो बलम् धृतिः वासुदेवात्मकान्यायु क्षेत्रम् क्षेत्रज्ञ एव च सर्वागमनमाचार्य प्रथमम् परिकल्पते आचार प्रभवो धर्म धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमम् चेदम् जगन्नारायणोद्भवम् योगो ज्ञानम् तथा साङ्ख्यम् विद्या शिल्पादिकर्म च वेदशास्त्राणि विज्ञानानि एतत् सर्वम् जनार्दनात् एको विष्णुर्महाद्भूतम् पृथग्भूतानैक्षरः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते वैश्वसव्ययः इमं स्तवम् भगवतो विष्णोर्व्यासेन कीर्तितम् पठ्यते ये चेत् पुरुषश्रेयः प्राप्नुयुः च विश्वेश्वरमजम् देवम् जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षम् न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नमः इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तमः भक्तानामनुरक्तानाम् त्राता भवजनार्दन श्रीभगवानुवाच यो माम् नाम सहस्रेण स्तोतुमिच्छति पाण्डव श्लोकमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशय ॐ नमः इति व्यास उवाच वासनाद् वासुदेवस्य वासितम् भुवनत्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते वासुदेव नमोऽस्तुते ॐ नमः इति पार्वतीवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितै नित्यम् श्रोतुमिच्छाम्यहम् प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने श्रीराम नाम वरानन ॐ नमः इति ब्रह्म उवाच नमोऽस्त्वान्ताय सहस्रमूर्तये सहस्रपादाक्ष शिरोरुभावरे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे ॐ नमः इति सञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतेर्ध्रुवानितेर्मतिर्मम श्रीभगवानुवाच अनन्यश्चिन्तयन्तो मां ये जना पर्युपासते तेषाम् नित्याभियुक्तानां योगक्षेमं वहाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृताम्
धर्म संस्थापनार्थाय संभवामि युगे युगे आर्ता विषण्णा शिथिलाश्च भीता घोरेषु च व्याधिवर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्त दुःखादि सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। सर्वं श्रीकृष्णार्पणमस्तु। हरे कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा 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 हरे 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 राम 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 हरे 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 कृष्णा कृष्णा हरे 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 राम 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 हरे हरे।